श्रीमान् वेङ्कटनाथार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीगोतास्तुति। श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराज हरिचन्दनयोगदृश्याम् साक्षात् क्षमां करुणया कमलामिवान्याम् बोधाम् अनन्यशरणः शरणं प्रपद्ये। श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराज हरिचन्दनयोगदृश्याम् साक्षात् क्षमां करुणयां कमलामिवान्याम् बोधाम् अनन्यशरणः शरणं प्रपद्ये। वैदेशिकश्रुतिगिराम् अपि भूयसीनाम् वर्णेषु मातिमहिमा नहि मातृशां ते इत्थं विदन्तम् अपि मां सहसैव घोते मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानाम् तुल्यां त्वदीयमणिनूपुरसिञ्चितानां घोते त्वमेव जननी त्वदभीष्टवार्हाम् वाचं प्रसन्नमधुरां मम संविदेहि। कृष्णान्वयेन ददतीं यमुनानुभावम् तीर्थैर्यदावतवगाह्य सरस्वतीं ते गोदे विकस्वरति यां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचकवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिधाम्ना तन्त्रीनिनादमधुरैश्च गिरां निकुम्भैः शोणातरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासि। वल्मीखतश्रवणतो वसुतात्मनस्ते जातो बभूव समुनिर्कवि सार्वभौमः गोदे किमद्भुतमिदं यदमे स्वधन्ते वक्त्रारविन्दमकरन्दनिभा प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव घोते भक्तिं निजां प्रणय भावनया गृह्णन्तः उच्चावचैर्विरह सङ्गमजैर्मुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः मातः समुत्थितवतीम् अतिविष्णुचित्तम् विश्वोपजीव्यम् अमृतं वचसा दुहानाम् तापश्चितं हिमरुचेरिव मूर्तिमन्याम् सन्तप्पयोधि दुहितुः सहजां विदुस्त्वाम् तातस्तु ते मधुपितस्तुतिलेशवश्यात् कर्णामृदैर्स्तुतिशतैरनवाप्तपूर्वम् वन्मौलिकन्तसुभगाम् उपहृत्य मालाम् देवे महत्तरपधानुगुणं प्रसादम् दिग्दक्षिणाभिपरिपक्त्रिम पुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वम् निद्रालुनापि नियतं निहिताः कटाक्षाः प्रायेण देवि भवती व्यपदेशयोगात् गोदावरी जगतितं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरतः कथं ते जातः स्वयंवरपतिः पुरुषः पुराणः
एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनाम् त्वत्पुस्तमाल्यशुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीम् पत्युस्तवेश्वरिमितप्रतिघातलोलाः बर्हादपत्ररुचिम् आरचयन्ति भृङ्गाः आमोदवद्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तरापि मौलिस्रजा तव मुकुन्द किरीटभाजा गोदे भवत्यधरिता खलु वैजयन्ती वन्मौलिधामनि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वनामधुलिहो विदतु स्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषम् विश्वायमान रजसा कमलेन नाभौ वक्षस्थले च कमलास्तन चन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालाम् चूडापथेन परिगृह्य तवोत्तरीयम् मालामपि त्वदलगैरधिवास्य धत्ताम् प्रायेण रङ्गपतिरेष बिभर्ति गोते सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरः स्वयमुत्तमाङ्गैः यं सर्वघन्त इति सादरम् उद्वहन्ति आमोदम् अन्यम् अधिगच्छति मालिकाभिः सोऽपि त्वदीय कुटिलालकवासिताभिः धन्ये समस्त जगतां विदुरुत्तमाङ्गे त्वन्मौलिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवा ददति त्वदीयानि आखेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिम् अभिष्टुवन्तः वाचालयन्ति वसुधे रसिकास्त्रिलोकीम् न्यूनाधिकत्वसमता विषयैर्विवादैः दूर्वाधलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः आसीत् अनुज्झितशिखावलकण्ठशोभम् माङ्गल्यधं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नादं त्वया कमलया च समेयिवांसम् मातश्चिरं निरविशन् निजम् आदिराज्यम् मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनि जनेभ्यपि रक्षणार्थम् रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपणयन् व्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धि फलधान रतस्य भर्तुः स्वातन्त्र्य दुर्व्यसनमर्मभिता निधानम् रञ्जेतटित्कुणवतो रमयैव गोधे कृष्णाम्बुतस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विष विनाश सुधा नदीं त्वाम् सन्तप्रपत्य समयन्त्यचिरेण तापान् जातापराधमपि माम् अनुकम्प्य गोथे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्य निर्भरतया जननी कुमारम्
स्तन्येन वर्तयति दष्टपयोदराभिः शतमकमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिर्स्रग्भिराकृष्टनादा विलसतु हृदि गोता विष्णुचित्तात्मजानः शतमकमणिनीलाचारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिताभिर्स्रग्भिराकृष्टनादा विलसतु हृदि गोता विष्णुचित्तात्मजानः इति विकसित भक्तेरुत्थितं वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोता स्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः शरणकमलसेवां शाश्वतीमप्युपैष्यन् इति विकसित भक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोता स्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः शरणकमलसेवां शाश्वतीमप्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तमहादेशिकाय नमः। ஸ்ரீ ஆண்டாள் ரங்கமன்னார் திருவடிகளே சரணம். சீரார் தூப்புள் திருவேங்கடமுடையான் திருவடிகளே சரணம்.